सदा ब्रह्मभूतं विकारादिहीनं विकारादिभूतं महेशादिवन्द्यम् अपारस्वरूपं स्वसंवेद्यमेकं नमामः सदा वक्रतुण्डं भजामः। अजं निर्विकल्पं कलाकालहीनं हृदिस्थं सदा साक्षिरूपं परेशं जनज्ञानकारं प्रकाशैर्विहीनं नमामः सदा वक्रतुण्डं भजामः। अनन्तस्वरूपं सदानन्दकन्दं प्रकाशस्वरूपं सदा सर्वगं तम् अनादिं गुणादिं गुणाधारभूतं नमामः सदा वक्रतुण्डं भजामः। धरावायुतेजोमयं तोयभावं सदाकाशरूपं महाभूतसंस्थम् अहङ्कारधारं तमोमात्रसंस्थं नमामः सदा वक्रतुण्डं भजामः। रविप्राणविष्णुप्रचेतोयमे सविधात्रश्विवैश्वानरेन्द्रप्रकाशम् दिशाम्बोधगं सर्वदेवाधिरूपं नमामः सदा वक्रतुण्डं भजामः। उपस्थत्वगुक्तीक्षणस्थप्रकाशं कराङ्घ्रिस्वरूपं कृतघ्राणजिह्वं गुदस्थं श्रुतिस्थं महाखप्रकाशं नमामः सदा वक्रतुण्डं भजामः। रजोरूपसृष्टिप्रकाशे विधिं तं सदा पालने केशवं सत्त्वसंस्थम् तमोरूपधारं हरं संहरं तं नमामः सदा वक्रतुण्डं भजामः। दिशाधीशरूपं सदा शास्वरूपं ग्रहादिप्रकाशं ध्रुवादिं खगस्थम् अनन्तोडुरूपं तदाकारहीनं नमामः सदा वक्रतुण्डं भजामः। महत्तत्त्वरूपं प्रधानस्वरूपम् अहङ्कारधारं त्रयीबोधकारम् अनाद्यन्तमाद्यं तदाधारपुच्छं नमामः सदा वक्रतुण्डं भजामः। सदा कर्मधारं फलैस्वर्गदं तम् अकर्मप्रकाशेन मुक्तिप्रदं तम् विकर्मादिना यातनाधारभूतं नमामः सदा वक्रतुण्डं भजामः। अलोभस्वरूपं सदा लोभधारं जनज्ञानकारं जनाधीशपालम् नृणां सिद्धिदं मानवं मानवस्थं नमामः सदा वक्रतुण्डं भजामः। लतावृक्षरूपं सदा पक्षिरूपं धनादिप्रकाशं सदा धान्यरूपं प्रसृत्पुत्रपौत्रादिनानास्वरूपं नमामः सदा वक्रतुण्डं भजामः। खगेशस्वरूपं वृषादिप्रशंस्थं मृगेन्द्रादिबोधं मृगेन्द्रस्वरूपं धराधारहेमाद्रिमेरुस्वरूपं नमामः सदा वक्रतुण्डं भजामः। सुवर्णादिधातुस्तसद्रङ्गसंस्थं समुद्रादिमेघस्वरूपं जलस्थं जले जन्तुमत्स्यादिनानाविभेदं नमामः सदा वक्रतुण्डं भजामः। सदा शेषनागादिनागस्वरूपं सदा नागभूषं च लीलाकरं तैः सुरारिस्वरूपं च दैत्यादिभूतं नमामः सदा वक्रतुण्डं भजामः। वरं पाशधारं सदा भक्तपोषं महापौरुषं मायिनं सिंहसंस्थं चतुर्बाहुधारं सदा विघ्ननाशं नमामः सदा वक्रतुण्डं भजामः। गणेशं गणेशादिवन्द्यं सुरेशं परं सर्वपूज्यं सुबोधादिगम्यं महावाक्यवेदान्तवेद्यं परेशं नमामः सदा वक्रतुण्डं भजामः। अनन्तावतारैः सदा पालयन्तं स्वधर्मादिसंस्थं जनं कारयन्तं सुरैर्दैत्यवैर्वन्द्यमेकं समं त्वां नमामः सदा वक्रतुण्डं भजामः। त्वया नाशितोऽयं महादैत्यभुवः सुशान्तेर्धरोऽयं कृतस्तेन विश्वम् अखण्डप्रहर्षेण युक्तं च तं वै नमामः सदा वक्रतुण्डं भजामः। न विन्दन्ति यं वेदवेदज्ञमर्त्या न विन्दन्ति यं शास्त्रशास्त्रज्ञभूपाः न विन्दन्ति यं योगयोगीशकाद्या नमामः सदा वक्रतुण्डं भजामः। न वेदाविदुर्यं च देवेन्द्रमुख्या न योगैर्मुनीन्द्रा वयं किं स्तुमश्च तथापि स्वबुद्ध्या स्तुतं वक्रतुण्डं नमामः सदा वक्रतुण्डं भजामः।